इतोपि छात्राः अत्रैव सन्ति। सभागृहं न गतवन्तः एव। व्यायामशिक्षकः कुत्र अस्ति? छात्राः सर्वे अत्र आगच्छन्तु, आगच्छन्तु अत्र। एकाम् अनुपङ्क्तिं कुर्वन्तु। सावधानेन सभागृहं गच्छेयुः। इदानीं कार्यक्रमः प्रारम्भः भवति। अतिथिमहोदयः अपि आगच्छति। यदा अतिथिमहोदयः आगच्छति तदा सर्वे उत्थाय गौरवं सूचयन्तु। सभागृहे सर्वे तूष्णीं भवेयुः। अहं सर्वान् पश्यामि। छात्राणां कृते अतिथिमहोदयः कानिचन हितवचनानि वदति। सर्वे तूष्णीम् उपविश्य सावधानेन शृण्वन्तु। अहं श्वः कक्षायां पृच्छामि, यः वा या कार्यक्रमस्य प्रारम्भतः समापनपर्यन्तं तूष्णीम् उपविशति तस्य वा तस्याः कृते श्वः पारितोषिकं लभ्यते। तूष्णीं तिष्ठन्ति किल? इदानीं गच्छन्तु, सभागृहं गच्छन्तु।